अभिवादये अहमस्मि नारायण दत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखाः वार्ताः। दिनद्वयस्य यात्राम् उद्दिश्य ब्रिटेन देशं सम्प्राप्तः प्रधानमन्त्री नरेन्द्र मोदी लण्डन नगरे जातं तदीयं भव्यं स्वागतं। प्रधानमन्त्री उक्तवान् एतस्याः यात्रायाः माध्यमेन संवर्धिता स्यात् द्विपक्षस्तरीया आर्थिकसहभागिता। तावदद्य ब्रिटेन देशस्य प्रधानमन्त्रिणा समम् असौ कुर्यात् मेलनं मुक्तव्यापारसन्धौ हस्ताक्षरणं सम्भवम्। विपक्षेण विधीयमानेन कोलाहलेन संसदि कार्यजातं दुष्प्रभावितम्। अद्य अपि बिहार मतदानसूचीप्रकरणे तुमुलकोलाहलस्य सम्भावना। उभयोः सदनयोः महत्त्वपूर्णानि विधेयकानि तावत् चर्चार्थं सूचीबद्धानि। केन्द्रीय मंत्री अमित शाहः अद्य नवराष्ट्रियसहकारितानीतेः कुर्यात् घोषणाम्। नवनीतिमाध्यमेन विकसितभारतस्य संकल्पः प्राप्स्यति इतोपि बलम्। बृहत्तमस्तरे वृत्त्यवसराः भविष्यन्ति तावत् सृष्टाः। षडधिक-द्विसहस्रतमाब्दसम्बद्धे मुम्बै रेल विस्फोटप्रकरणे उच्चतमन्यायालये वादश्रवणमद्य। सर्वेषाम् अपि 12 आरोपिणां मोचनाय विहितं निर्णयं महाराष्ट्रप्रशासनं विचाराय उपस्थापितवत्। अथ शत्रुञ्जयक्रीडायां दिव्या देशमुखेन सृष्टः इतिहासः। फिडे इत्यस्य महिला विश्वचषकप्रतियोगितायाः निर्णायके द्वन्द्वे प्राप्तप्रवेशा प्रथमा भारतीय क्रीडिका जाता दिव्या। कोनेरु हम्पी इत्यसौ अद्य उपान्त्यचक्रे अवतरेत्। सम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी द्विदिवसीयां यात्राम् उद्दिश्य गतदिने यूनाइटेड किंगडम इत्येतस्य लण्डन नगरीं सम्प्राप्तः, यत्र तदीयं भव्यं स्वागतं जातम्। विशेषतः प्रधानमन्त्रिणः स्वागतार्थं सभागारपरिसरे प्रभूतसंख्यायां समुपस्थिताः प्रवासिनः भारतीयाः अपि प्रधानमन्त्रिणः सोत्साहम् अभिनन्दनं कृतवन्तः। तावत् प्रधानमन्त्री मोदी कथितवान् यत् एतद् यात्रामाध्यमेन देशयोः मध्ये आर्थिकसहभागिता इतोपि सुदृढा भविष्यति। एतस्याः यात्रायाः उद्देश्यं देशद्वयस्य जनानां समृद्धेः, विकासः, वृत्त्यवसरसर्जनसंवर्धनं च इति। प्रधानमन्त्रिणः ब्रिटेन देशस्य एषा चतुर्थी यात्रा अस्ति। एषा यात्रा व्यापकद्विपक्षस्तरीयसम्बन्धान् इतोपि दृढयितुं महत्त्वपूर्णपदक्रमत्वेन सिद्धा भविष्यति। तावत् लण्डन नगरे प्रधानमन्त्रिणः नरेन्द्र मोदिनः अथ ब्रिटेन देशस्य प्रधानमन्त्रिणः कीर् स्टार्मर् इत्यसौ द्विपक्षस्तरीयाः वार्ताः करिष्यतः। सूचनानुगुणं प्रविधि, रक्षा, सुरक्षा, पर्यावरण, स्वास्थ्य, शिक्षादिषु क्षेत्रेषु अथ पारस्परिक सहयोग संपर्क समेधन दिशि च उभाभ्यां नेतृभ्यां चर्चा विधास्यते। अवधेयं यत् प्रधानमन्त्री मोदी ब्रिटेन देशस्य प्रधानमन्त्रिणः कीर् स्टार्मर् इत्येतस्य निमन्त्रणे लण्डन नगरस्य द्विदिवसीय यात्रायाम् अस्ति। उपराष्ट्रपतिपदस्य निर्वाचनार्थं निर्वाचनायोगेन सम्बद्धा प्रक्रिया प्रारब्धा अस्ति। 24-300तमस्य अनुच्छेदस्य अन्तर्गतं भारतस्य उपराष्ट्रपतिपदनिर्वाचनार्थं निर्वाचनायोगः निर्वाचनाधिकारं प्राप्नोति। तावत् भारतस्य निर्वाचनायोगेन ऐषमः उपराष्ट्रपतिपदनिर्वाचनाय सम्बद्धाः सज्जताः समारब्धाः। इत्थं सज्जतासम्बद्धानां व्यवस्थानां सम्पादनात् पूर्वं भारतस्य उपराष्ट्रपतिपदनिर्वाचनाय कार्यक्रमस्य घोषणा शीघ्रमेव करिष्यते। संसदः प्रावृट्सत्रस्य अद्य चतुर्थं दिनमस्ति। उभयोः सदनयोः अद्य विधेयकद्वयम् उपस्थापितं स्यात्। एतदनु लोकसभायां केन्द्रीयविधिमन्त्री अर्जुनराम मेघवालः गोवाराज्यविधानसभायाः निर्वाचनक्षेत्रेषु अनुसूचितजनजातीनां प्रतिनिधित्वस्य समायोजनपरं विधेयकं प्रस्तुयात्। तत्रैव वाणिज्यपोतपरिवहनजलमार्गमन्त्री सर्बानन्द सोनोवालः द्वितीयं वाणिज्यपोतपरिवहनविधेयकम् उपस्थापयेत्। तावत् राज्यसभायामपि अद्य विधेयकद्वयं चर्चार्थम्
अभ्युपगमनार्थं च उपस्थापितं स्यात्। उच्चसदने ऐषमः सामुद्रिकवस्तुवहनविधेयकम् अथ तटीयपोतपरिवहनविधेयकम् अपि उपस्थापिते स्याताम्। एतद्वयमपि विधेयकं पोतपरिवहनजलमार्गमन्त्री सर्बानन्द सोनोवालः सदने उपस्थापयेत्। सममेव उभयोः सदनयोः समायोज्यमाने प्रश्नकालावधौ विभिन्नाः मन्त्रालयाः प्रश्नान् अपि उत्तरिष्यन्ति। संसदः प्रावृट्सत्रं प्रवर्तमानं, यत्र सदनद्वयस्य कार्यजातं विपक्षिदलानां सततकोलाहलकारणात् ह्यः तृतीये दिने अपि मध्ये मध्ये परिबाधितं जातम्। ह्यः अपि विपक्षिदलसम्बद्धानां सांसदानां सदनगतोद्घोषैः एव कार्यजातस्य आरम्भः अथ मध्ये अवधानमपि अभवत्। लोकसभाध्यक्षः ओम बिरलावर्यः एतस्मिन् क्रमे सर्वं समीक्ष्य अवदत् यत् सदनमेतत् चर्चार्थं किं वा संवादार्थमस्ति, न तु केवलोद्घोषार्थमिति। असौ सर्वानपि सांसदान् सदनगतशिष्टाचारानुगुणं विरोधम् अथ ततोपि कार्यजातसम्पादनार्थम् आग्रहं कृतवान्। विपक्षगत कोलाहलकारणात् वारं सदनगत कार्यावरोधक्रमे अपि ह्यः लोकसभायां केन्द्रीय युव प्रकरण खेलमंत्री डॉक्टर मनसुख मांडविया इत्यसौ ऐषमः राष्ट्रीय खेल शासन विधेयकम् अथ राष्ट्रीय मादकौषध विरोधी संशोधन विधेयकं प्रस्तुतवान्। राष्ट्रीय खेल शासन विधेयकस्य उद्देश्यं वस्तुतः खेलप्रचारः, खेलसम्बद्धानां परिदेवनानां विवादानां च निराकरणाय प्रभावव्यवस्थायाः स्थापनं च अस्ति। अपरत्र ऐषमः राष्ट्रीय मादकौषध विरोधी संशोधन विधेयकस्य उद्देश्यं तु मादकौषध विरोधी विधीनाम् आधिक्येन प्रभावीकरणं, वैश्विकमानकानाम् अनुरूपं च सर्वं व्यवस्थापनमस्ति। तावत् संसदि विपक्षिदलीयानां सांसदानां निरन्तरकोलाहलक्रमं वीक्ष्य केन्द्रीयमन्त्री गिरिराजसिंहः साक्षेपम् अवदत् यत् संसदि विपक्षः जनहितकार्यस्थगनार्थं केवलं सततं कोलाहलं जनयति इति अत्यन्तं गर्हितम्। अत्र प्रशासनं तु एकैकविषयं स्वीकृत्य चर्चार्थं सन्नद्धं, परं विपक्षिदलीयाः सांसदाः तु चर्चानुष्ठाने प्रश्नोत्थापनादिकं विहाय केवलं कोलाहलसम्पादने एव रताः लक्ष्यन्ते। तेन उक्तं यत् एतत् समेत्य बिहारराज्ये जनगणनायाः विषये अपि प्रशासनं विध्यनुगुणमेव सर्वं कार्यं सम्पादयति, परम् एतस्मिन् विषये अपि विपक्षः सहयोगस्य स्थाने भ्रमोत्पादनार्थं कोलाहलमात्रं जनयति इति। ये दादागिरी है, दादागिरी के सिवा और कुछ नहीं है। जहां तक SIR का है, बिहार में भी कल गुंडागर्दी हुआ विधानसभा के अंदर, यहाँ भी ये अराजकता फैला रहे हैं, आने वाले सांसदों को रोक रहे हैं, उनके द्वार पे खड़े हैं। क्या मैं पूछना चाहता हूँ कि सारे चीज जब सामने में है, मृतक के बदले कोई मृतक को अब वोट डालने आएंगे नहीं, तो उसमें क्या आपत्ति है? क्या जो बाहर शिफ्ट हो गए हैं उनमें क्या आपत्ति है? क्या जो भारत के नागरिक नहीं हैं उनको वोट डालने दिया जाए? ये जानबूझ करके भ्रम और अराजकता फैलाने की कोशिश विपक्ष कर रहा है। केन्द्रीय कृषि मंत्री शिवराज सिंह चौहानः विपक्षस्य संसद्गतं कोलाहलपरं व्यवहारं समीक्ष्य सर्वमेतदाचरणं लोकतन्त्राय लज्जास्पदम् इत्येवं वर्णितवान्। असौ अवदत् यत् इदानीं विपक्षः केवलं कोलाहलं जनयितुमेव संसदि आगच्छति। अद्यत्वे विपक्षेण लोकतन्त्रं कोलाहलतन्त्रे परिवर्त्यमानम्। एते विपक्षिदलीयाः सांसदाः बहिः गत्वा संसदि चर्चां करिष्यामः इति वदन्ति, परन्तु अत्र सदने तु संसद्गतां चर्चाम् अपि न अनुमन्यन्ते। वस्तुतः विपक्षः स्वार्थे एतावान् अन्धः जातः यत् तेषु निर्धनवर्गस्य, देशस्य अन्नप्रदातृवर्गस्य किं वा कृषकाणां हिते, देशस्य हितसम्बद्धे अन्यस्मिन् कस्मिंश्चित् प्रकरणे प्रश्ने वा तेषां रुचिः नास्ति। समग्रतः अधुना विपक्षस्य द्विमुखं चरित्रं जनसामान्यसम्मुखमागतमस्ति इति शिवराज सिंह चौहानः प्रतिपादितवान्। केन्द्रीय मंत्री अमित शाहः अद्य नवराष्ट्रीय सहकारिता नीतेः घोषणां कुर्यात्। अत्रावसरे राष्ट्रीय सहकारी नीतेः प्रारूप समितेः सदस्यः, समेषां राष्ट्रीय सहकारी संघानाम् अध्यक्षाः, प्रबन्धनिदेशकाः, मन्त्रालयस्य वरिष्ठाः अधिकारिणः च उपस्थिताः भवेयुः।
नवनीतिमाध्यमेन विकसितभारतस्य सङ्कल्पः बलं प्राप्स्यति तावत् बृहत्तमस्तरे वृत्त्यवसराः अपि सृष्टाः भविष्यन्ति। षडधिक-द्विसहस्रतमाब्दसम्बद्धे मुम्बै रेल विस्फोटप्रकरणे उच्चतमन्यायालये अद्य वादश्रवणं समाचरितं स्यात्। तावत् प्रकरणे एतस्मिन् सर्वेषाम् अपि 12 आरोपिणां मोचनाय विहितं निर्णयं महाराष्ट्रप्रशासनं विचाराय पुनः उपस्थापितवत्। अवधेयं यत् षडधिक-द्विसहस्रतमाब्दे मुम्बै रेलयाने अनुक्रमं जाते विस्फोटप्रकरणे वस्तुतः शतशः जनाः निधनं गताः आसन्। प्रायः 800 जनाः च व्रणिताः अपि अभवन्। मैनचेस्टर नगरस्य ओल्ड ट्रेफर्ड क्रीडाङ्गणे भारत-इंग्लैण्ड दलयोः मध्ये पञ्चनिकषस्पर्धा समन्वितायाः श्रृङ्खलायाः चतुर्थनिकषस्पर्धा ह्यः प्रभृति समारब्धा। ह्यः प्रथमदिवसस्य अन्ते भारतेन स्वकीयप्रथमपर्याये चतुस्तोभहानिपुरस्सरं 64,200 धावनाङ्काः अर्जिताः। ध्यानास्पदमस्ति यत् इंग्लैण्ड-दलं श्रृङ्खलायां हि एतस्यां स्पर्धाद्वयं विजित्य अग्रताम् अधिगत पूर्वमस्ति। चतुर्थनिकषस्पर्धायां विजयं प्राप्य श्रृङ्खलाम् अपि स्वायत्तीकर्तुम् इंग्लैण्ड-दलं प्रयतेत, परं भारतीयदलस्य तु प्रयासविशेषः स्पर्धायाम् एतस्यां जयार्जनेन सह श्रृङ्खलायां समत्वस्थित्यर्जनम् इति अस्ति। शत्रुञ्जयक्रीडायां दिव्या देशमुखेन इतिहासः सृष्टः अस्ति। एतदनु दिव्या फिडे इत्यस्य महिला विश्वचषकप्रतियोगितायाः निर्णायके द्वन्द्वे प्राप्तप्रवेशा प्रथमा भारतीयक्रीडिका संवृत्ता अस्ति। तावद् अद्य आयोज्यमाने द्वन्द्वे कोनेरु हम्पी इत्यसौ उपान्त्यचक्रीयां स्पर्धां खेलेत्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।